राजोवाच अनाद्य विद्योपहतात्मसंविदः तन्मूल संसार परिश्रमातुराः यदृच्छयेहोपसृतायमाप्नुयुः विमुक्तिदो नः परमो गुरुर्भवान् जनो बुधोऽयं निजकर्मबन्धनः सुखेच्छया कर्म समीहते सुखम् यत्सेवया तां विधुनोत्यसन्मतिं ग्रन्थिं स भिन्द्याद्हृदयं स नो गुरुः यत्सेवयाग्नेरिव रुद्ररोदनं पुमान् विजह्यान्मलमात्मनस्तमः भजेत वर्णं निजमेष सोऽव्ययो भूयात् स ईशः परमो गुरोर्गुरुः न यत् प्रसादायुतभागलेशमन्ये च देवा गुरवो जनाः स्वयं कर्तुं समेताः प्रभवन्ति पुंसः तमीश्वरं त्वां शरणं प्रपद्ये अचक्षुरन्धस्य यथाग्रणीः कृतः तथा जनस्याविदुषो बुधो गुरुः त्वमर्कदृक् सर्वदृशां समीक्षणो वृतो गुरुर्नः स्वगतिं बुभुत्सतां जनो जनस्यादिशते सतीं मतिं यया प्रपद्येत दुरत्ययं तमः त्वं त्वव्ययं ज्ञानममोघमञ्जसा प्रपद्यते येन जनो निजं पदं त्वं सर्वलोकस्य सुहृत्प्रियेश्वरो ह्यात्मा गुरुर्ज्ञानमभीष्टसिद्धिः तथापि लोको न भवन्तमन्धधीः जानाति सन्तं हृदि बद्धकामः तं त्वामहं देववरं वरेण्यं प्रपद्य ईशं प्रतिबोधनाय छिन्ध्यर्थदीपैर्भगवन्वचोभिः ग्रन्थीन् हृदयान् विवृणु स्वमुखः